श्रीमद् रामायणे सुन्दरकाण्डे सप्तमः सर्गः। सवेश्मजालं बलवान् ददर्श व्यासक्तवैदूर्यसुवर्णजालं यथा महत्प्रावृषिमेघजालं विद्युद्विनद्धं सविहङ्गजालं निवेशनानां विविधाश्च शालाः प्रधानशृङ्गायुधचापशालाः मनोहरा चापि पुनर्विशाला ददर्श वेश्मादृषु चन्द्रशालाः गृहाणि नाना वसुराजितानि देवासुरैश्चापि सुपूजितानि सर्वैश्च दोषैः परिवर्जितानि कपिर्ददर्श स्वबलार्जितानि तानि प्रयत्नाभिसमाहितानि मयेन साक्षादिव निर्मितानि महीतले सर्वगुणोत्तराणि ददर्श लङ्घाधिपतिर्गृहाणि ततो ददर्शोच्छ्रितमेघरूपं मनोहरं काञ्चनचारुरूपं रक्षोदीपस्यात्मबलानुरूपं गृहोत्तमं ह्यप्रतिरूपरूपम् महीतले स्वर्गमिव प्रकीर्णं श्रिया ज्वलन्तं बहुरत्नकीर्णं नानातरूणां कुसुमावकीर्णं गिरेरिवाग्रं रजसावकीर्णं नारीप्रवेगैरिव दीप्यमानं तडिद्भिरम्बोदवदर्च्यमानं हंसप्रवेगैरिव वाह्यमानं श्रियायुतं केसुकृतां विमानं यथा नगाग्रं बहुधातु चित्रं यथा नभश्चग्रहचन्द्रचित्रं ददर्शयुक्तीकृतमेघचित्रं विमानरत्नं बहुरत्नचित्रं महीकृता पर्वतराजिपूर्णा शैलाकृता वृक्षवितानपूर्णाः वृक्षाकृता पुष्पवितानपूर्णाः पुष्पं कृतं केसरपत्रपूर्णं कृतानि वेश्मानि च पाण्डरानि तथा सुपुष्पान्यपि पुष्कराणि पुनश्च पद्मानि स केसरानि धन्यानि चित्राणि तथा वनानि पुष्पाह्वयं नाम विराजमानं रत्नप्रभाभिश्च विघूर्णमानं वेश्मोत्तमानं मानाम् अपि चोच्यमानं वेश्मोत्तमानाम् अपि चोच्यमानं महाकपिस्तत्र महाविमानं कृताश्च वैडूर्यमया विहङ्गाः रूप्यप्रवालैश्च यथा विहङ्गाः चित्राश्च नानावसुभिर्भुजङ्गाः जात्यानुरूपास्तुरगाः सुभङ्गाः प्रवालजाम्बूनदपुष्पपक्षाः सलीलम् आवर्जितसिंहपक्षाः कामस्य साक्षादिव भान्ति पक्षाः कृता विहङ्गाः सुमुखाः सुपक्षाः नियुज्यमानास्तु गजाः सुहस्ताः सकेसराच्चोत्पलपत्रहस्ताः बभूव देवी च कृता सुहस्ता लक्ष्मीस्तदा पद्मिनी पद्महस्ता इतीव तद्गृहमभिगम्य शोभनं सविस्मयो नगमिव चारुशोभनं पुनश्च तत् परमसुगन्धिसुन्दरं हिमात्यये नगमिव चारुकन्दरं ततः सतां कविरभिपत्य पूजितां चरण्पुरीं दशमुखबाहुपालिताम् अदृश्यतां जनकसुतां सुपूजितां सुदुःखितपदिगुणवेगनिर्जितां ततस्तदा बहुविधभावितात्मनः कृतात्मनो जनकसुतां सुवत्मनः अपश्यतो भवदधिदुःखितं मनः सुचक्षुषः प्रविचरतो महात्मनः इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे सप्तमः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम आञ्जनेयमूर्ति की जय सद्गुरुनाथ महाराज की जय। श्री
श्रीमद् रामायणे सुन्दरकाण्डे अष्टमः सर्गः। स तस्य मध्ये भवनस्य संस्थितं महद्विमानं बहुरत्नचित्रितं प्रदप्तजाम्बूनदजालकृत्रिमं ददर्श वीरः पवनात्मजः कपिः। तदप्रमेया प्रतिकारकृत्रिमं कृतं स्वयं साध्विति विश्वकर्मणा दिवङ्गतं वायुपथे प्रतिष्ठितं व्यजाजत् आदित्यपदस्य लक्ष्मवत्। न तत्र किञ्चिन्न कृतं प्रयत्नतो न तत्र किञ्चिन्न महार्घरत्नवत् न ते विशेषानि यथा सुरेष्वपि न तत्र किञ्चिन्न महाविशेषवत्। तपःसमाधानपराक्रमार्जितं मनःसमाधानविचारचारिणम् अनेकसंस्थानविशेषनिर्मितं ततस्ततस्तुल्यविशेषदर्शनं मनःसमाधाय तु शीघ्रकामिनं दुरावरं मारुततुल्यगामिनं महात्मनां पुण्यकृतामहद्दिनां यशस्विनाम् अग्र्यमुदामिवालयम्। विशेषमालाम्ब्य विशेषसंस्थितं विचित्रकूटं बहुकूटमण्डितं मनोभिरामं शरदिन्दुनिर्मलं विचित्रकूटं शिखरं गिरेर्यथा वहन्ति यं कुण्डलशोभिताननाः महाशना व्योमचरा निशाचराः विवृत्तविध्वस्तविशाललोचनाः महाजवा भूतगणाः सहस्रशः। वसन्तपुष्पोत्करचारुदर्शनं वसन्तमासादपि कान्तदर्शनं सपुष्पकं तत्र विमानमुत्तमं दशर्षत्तद्वानरवीरसत्तमः। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे अष्टमः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।